श्रीगुरुभ्यो नमः। हानौतु उपायनशब्दशेषत्वात् कुशाच्छन्दस्तुत्युपगानवत् तदुक्तम्। अस्मिन् अधिकरणे स्तुत्युपसंहारः इति कश्चन विषयः चिन्त्यते। अस्ति ताण्डिनां श्रुतिः अश्वैव रोमाणि विधूय पापं चन्द्रैव राहोर्मुखात् प्रमुच्य धूत्वा शरीरमकृतं कृतात्मा ब्रह्मलोकमभिसंभवामि इति। तथा आधर्वणिकानां तदा विद्वान् पुण्यपापे विधूय निरञ्जनः परमं साम्यमुपैति। तथा शाट्यायनिनः पठन्ति तस्य पुत्राः दायमुपयन्ति सुहृदः साधुकृत्यां द्विषन्तः पापकृत्याम् इति। तथैव कौशीतकिनः तत्सुकृतदुष्कृते विधूनुते तस्य प्रियाः ज्ञातयः सुकृतम् उपयन्ति अप्रियाः दुष्कृतम् इति। इत्यादीनि वाक्यानि इदानीं गृहीतानि वर्तन्ते। अत्र किं भवति, यः विद्वान् सः पुण्यपापे विधूय प्राप्तव्यं फलं प्राप्नोति इति सामान्यतः अर्थः। विद्वान् इत्यनेन उपासकोऽपि गृह्यते, निर्गुणतत्त्वज्ञानी अपि गृह्यते। उपासकस्तावत् ब्रह्मलोकं गच्छति, तस्य पुण्यपापविधूननं पुण्यपापनाशः भवति वा इत्युक्ते तस्यापि भवति। यद्यपि सर्वेषां पुण्यानां नाशस्तु न वक्तुं शक्यते, ब्रह्मलोके गत्वा इतः परं तत्रत्य भोगः तेन प्राप्तव्यः अस्ति। यद्यपि तथापि ब्रह्मलोकं गतस्य पुनः इहलोके प्रत्यागमनं नास्ति इति वर्तते खलु। अत एव क्रममुक्तिः इत्युच्यते। तस्मात् इहलोके वा अन्यत्र स्वर्गादिलोकेषु वा यत्किञ्चित् पुण्यं वा पापं, पुण्यस्य वा पापस्य वा फलं भोक्तव्यमस्ति, तस्य भोगः इतः परं नास्ति इति कृत्वा ब्रह्मलोकप्रापकपुण्यं व्यतिरिक्तपुण्यस्य पापसामान्यस्य च नाशः तस्यापि अस्ति। कश्चित् सङ्कोचः क्रियते तावदेव। ब्रह्मलोकप्रापकपुण्यं न नश्यति, तद्व्यतिरिक्तं सर्वं नश्यति, पापञ्च सर्वात्मना नश्यति इति तस्य वर्तते। निर्गुणज्ञानवतस्तु साक्षात्कारवतस्तु सर्वांशेन पुण्यपापयोर्नाशः इति च वर्तते। एतत् प्रतिपादकानि कानिचित् वाक्यानि अश्वैव रोमाणि विधूय, अन्यत्र शाखायां पठितानि वाक्यानि भवन्ति। अश्वैव रोमाणि विधूय पापम्, अश्वः यथा रोमाणि त्यजति एवमेव कम्पनं कृत्वा अश्वः शरीरस्य चालनं कृत्वा रोमाणि त्यजति। तद्दृष्टान्तीकृत्य वदति श्रुतिः, अश्वः इव रोमाणि विधूय पापं विधूय चन्द्रैव राहोर्मुखात् प्रमुच्य, राहोर्मुखात् चन्द्रः यथा प्रमुच्यते तद्वत् धृत्वा शरीरम् अकृतं कृतात्मा ब्रह्मलोकम् अभिसंभवामि इति। शरीरं धृत्वा अकृतम् इत्यस्य कः अर्थः इति द्रष्टव्यम्। अकृतं शरीरम्, अकृतम् इति शरीरस्य विशेषणम्। अस्तु पश्यामः तस्य अर्थः कः इति द्रष्टव्यं। छान्दोग्ये एव अस्ति, भाष्ये द्रष्टव्यम्। अकृतं कृतात्मा, कृतकृत्यः इत्यर्थः। ब्रह्मलोकम् अभिसंभवामि इति तत्र तस्य सङ्कल्पः उच्यते उपासकस्य, ब्रह्मलोकं प्राप्नोमि इति। एवम् आथर्वणिकानां वाक्यं मुण्डकोपनिषदि
तथा विद्वान् पुण्यपापे विधूय निरञ्जनः परमं साम्यम् उपैति। इदं तु क्रममुक्तिविषये नास्ति, निर्गुणमुक्तिविषये। तथा शाट्यायनिनः पठन्ति, तस्य पुत्राः दायमुपयन्ति सुहृदः साधुकृत्यां दुषन्तः पापकृत्याम् इति। अत्र केवलं कः विशेषः, अस्मिन् वाक्ये अयं पुण्यपापे त्यजति इत्येतावन्मात्रं न, किञ्चित् अधिकं वर्तते। अनेन यत् त्यक्तं तद् अन्ये स्वीकुर्वन्ति इति अधिकं दृश्यते। तस्य पुत्राः दायमुपयन्ति, तेन यत् या सम्पद आर्जिता वर्तते तां सम्पदं पुत्राः स्वीकुर्वन्ति। सुहृदः साधुकृत्यां पुण्यानि यानि कृतानि अनेन तानि पुण्यानि तत् सुहृदां कृते गच्छन्ति। दुषन्तः पापकृत्याम्, अस्य पापकृत्यानि पापकर्माणि तस्य शत्रोः कृते तं ये द्विषन्ति तेषां कृते गच्छन्ति। एवञ्च तस्य तत्त्वज्ञानिनः ये अनुकूलाः तान् प्रति पुण्यानि गच्छन्ति, ये प्रातिकूल्यं कृतवन्तः तेषां कृते तस्य पापं गच्छति इति। यतः तस्य इतः परम् उपयोगो, तत्त्वज्ञानिनः इतः परम् उपयोगो नास्ति। तत्त्वज्ञानी वा भवतु, विद्वान् तत्र उपासको वा भवतु, यत् तेन त्यज्यते तस्य उपयोगाभावात् तदन्ये स्वीकुर्वन्ति इति अधिकं वर्तते। तथैव कौशीतकिनः तत् सुकृतदुष्कृते विधूनुते, तस्य प्रियाः ज्ञातयः सुकृतम् उपयन्ति अप्रियाः दुष्कृतम् इति। इदानीम् अत्र विचारः आरभ्यते। तदिह क्वचित् सुकृतदुष्कृतयोर्हानं श्रूयते, क्वचित् तयोरेव विभागेन प्रियैरप्रियैश्च उपायनं, क्वचित् तु उभयमपि हानम् उपायनं च। तत् यत्र उभयं श्रूयते तत्र तावत् न किञ्चित् वक्तव्यमस्ति। पश्यन्तु, कस्यांश्चित् श्रुतौ हानं वर्तते, अयं पुण्यपापे त्यजति इत्यस्ति। कुत्रचित् अयं त्यजति इति नास्ति, अन्ये स्वीकुर्वन्ति इति वर्तते। कुत्रचित् उभयं वर्तते। एवञ्च इदानीम् एतद्वशात् शङ्का, अत्र यत्र यत् न श्रुतं तत्र तत् उपसंहर्तव्यं न वा इति। उपसंहर्तव्यम् इति सिद्धान्तः क्रियते। अतः अयं स्तुत्युपसंहारः इत्युच्यते। स्तुत्युपसंहारः इति किमर्थं वक्तव्यम् इत्युक्ते, इदं सर्वं वस्तुगत्या स्तुत्यर्थमेव उच्यते। अयं पुण्यपापे त्यजति, अन्ये तत् स्वीकुर्वन्ति। त्यजति इत्यपि एतत् बुद्धिपूर्वकत्यागः न, स्वयमेव गच्छति। अश्वैव रोमाणि पापं त्यजति इति एवं नास्ति। तत्र त्यजति इत्यत्र मुख्यार्थो न, त्यजति इति एकोऽर्थः बुद्धिपूर्वकम् इतः परं मम पापं पुण्यं च नापेक्षते, एवं त्यक्ष्यामि, एवं त्यजति इति नास्ति। पापं पुण्यं, पापपुण्ययोः सम्बन्धो न भवति, अथवा पापपुण्ये नश्यतः इत्येव तात्पर्यम्। अन्ये स्वीकुर्वन्ति यदि यद्वर्तते तदपि स्तुत्यर्थमेव। यतः अन्यस्य पुण्यं वा पापं वा अन्येन स्वीकर्तुं कथमपि न शक्यते, पुण्यपापयोः सङ्क्रम अनङ्गीकारात्। अतः अन्यस्य स्वीकारः इत्यपि न सम्भवति। तर्हि कः अभिप्रायः, ये तत्र सुहृदः आनुकूल्यं कुर्वन्ति तेषां कृते पुण्यम्, अस्यैव पुण्यं तस्य कृते गच्छति इति तु तत्र तात्पर्यं नास्ति। तस्य ये तत्त्वज्ञानिनः तेषां सेवाकरणेन तस्य पुण्यं भवति इत्यत्रैव तात्पर्यं। तदीयसेवया उत्पद्यते पुण्यं, न तु एतदीयं पुण्यं तस्य कृते गच्छति इति नास्ति। एवमेव तदीयनिन्दया तस्य कृते पापम् आगच्छति, एतदीयं पापं तत्र गच्छति इति तु नास्ति। एवञ्च स्तुत्यर्थमेव इदमुक्तम् इति तु स्थितं। स्तुत्यर्थमुक्तं चेदपि तद् सङ्ग्राह्यं न वा इति विचारः। सङ्ग्राह्यम् इति सिद्धान्तः क्रियते। यत्र एकमात्रं श्रुतं, नाम त्यागश्रुतः, अन्येन स्वीकारो भवति इति नोक्तं। यथा इदानीं ताण्डिनां श्रुतिं पश्यन्तु। अश्वैव रोमाणि विधूय पापं चन्द्रैव राहोर्मुखात् प्रमुच्य धृत्वा शरीरमकृतं कृतात्मा ब्रह्मलोकम् अभिसम्भवामि इत्यस्ति। अन्यः स्वीकरोति इति नास्ति, अयं त्यजति इति वर्तते। एवं मुण्डकश्रुतौ अपि तदा विद्वान् पुण्यपापे विधूय इत्यस्ति, अन्यः स्वीकरोति इति नास्ति।
शाट्यायनिनां वाक्यं यदस्ति तत्र कथमस्ति तस्य पुत्राः दायमुपयन्ति सुहृदः साधुकृत्यां दिशन्तः पापकृत्याम् इति वर्तते। अयं त्यजति इति नास्ति, अन्ये स्वीकुर्वन्ति इति वर्तते। कौशीतकिनां वाक्ये तत् सुकृतदुष्कृते विधूनुते, अयं त्यजति, विधूनुते इत्युक्ते त्यजति इत्यर्थः। तस्य प्रियाः ज्ञातयः सुकृतम् उपयन्ति, अप्रियाः दुष्कृतम्, अन्ये स्वीकुर्वन्ति इति च वर्तते। एवञ्च उभयं श्रुतं। तत् विद्वत्कर्तृकः त्यागोऽपि श्रुतः, अन्यकर्तृकः स्वीकारोऽपि श्रुतः। तत्र तु चिन्ता नास्ति। यत्र एकमात्रं श्रुतं तत्र इतरद् उपसंहर्तव्यं न वा इति इदानीं विचार्यते इति पठामः। तदिह क्वचित् सुकृतदुष्कृतयोर्हानं श्रूयते, क्वचित् तयोरेव विभागेन प्रियैरप्रियैश्च उपायनं नाम स्वीकारः। विभागेन प्रियाः पुण्यं स्वीकुर्वन्ति, अप्रियाः पापं स्वीकुर्वन्ति इत्येवं। क्वचित् तु उभयं हानम् उपादानं च। तद् यत्र उभयं श्रूयते तत्र तावत् न किञ्चित् वक्तव्यमस्ति। यत्रापि उपायनमेव श्रूयते न हानं, तत्रापि अर्थादेव हानं सन्निपतेत्। अयमपि विशेषः। यत्र अन्यः स्वीकरोति इति वर्तते, अयं त्यजति इति न वर्तते, तत्रापि सन्देहो न भवति। कुतो न भवति इत्युक्ते अन्येन स्वीकर्तव्यं चेत् अनेन त्यक्तव्यं खलु। अनेन यदि न त्यज्यते तर्हि अन्येन स्वीक्रियते इति वक्तुं शक्यते वा? न शक्यते। अतः स्वीकारान्यथानुपपत्या एव अयं त्यजति इति कल्पयितुं शक्यते। अतः तत्रापि क्लेशो नास्ति, विचारस्य अवकाशो नास्ति। परन्तु अन्यैः आत्मीययो तत्र इदमेव अस्यैव उपपादनं क्रियते। अन्यैः आत्मीययोः सुकृतदुष्कृतयोः उपेयमानयोः आवश्यकत्वात् हानस्य। अन्येन यदि उपेयते तर्हि अनेन हि त्यज्यते इति अवश्यम् अपेक्षते। अयं यदि न त्यजति तर्हि अन्येन स्वीकर्तुं न शक्यते इति आवश्यकत्वात्, हानस्य आवश्यकत्वात् हानं तत्र सम्भवति इति कल्पयितुं शक्यते। यत्र तु हानमेव श्रूयते न उपायनं, तत्र उपायनं सन्निपतेत् न वा इति विचिकित्सायाम्। इदमेव अत्र विचिकित्स्यते। यतोहि अनेन त्यज्यते इति अस्ति, अन्येन स्वीक्रियते इति नास्ति इति मन्यताम्। तर्हि अन्येन स्वीकर्तव्यम् इति किमर्थम् इत्युक्ते त्यागस्तु अन्यदीयस्वीकारं विना त्यागो न सम्भवति इति नास्ति। अन्यदीयस्वीकारं विना अनेन त्यक्तुं न शक्यते इति नास्ति। अनेन एतदीयत्यागं विना अन्येन स्वीकर्तुं न शक्यते इति वर्तते। परन्तु अन्येन न स्वीक्रियते चेत् अनेन त्यक्तुं न शक्यते इति नास्ति। तस्मात् तत्र अर्थापत्तिः न प्रवर्तते। अतः शङ्का। यत्र तु हानमेव श्रूयते न उपायनं, तत्र उपायनं सन्निपतेद्वा न वा इति विचिकित्सायाम्। अश्रवणात् असन्निपातः। श्रुतौ नोक्तं तर्हि न स्वीकर्तव्यं, तत्र उपसंहारो न कर्तव्यः। अयमपि उपसंहारविचार एव। यत्र हानमात्रं श्रुतं तत्र उपायनम् उपसंहर्तव्यं न वा इत्युक्ते न उपसंहर्तव्यम् अश्रवणात्। विद्यान्तरगोचरत्वाच्च शाखान्तरीयस्य श्रवणस्य। शाखान्तरे यत् श्रुतं तदुपसंह्रियताम् इत्युक्ते न, तस्यां विद्यायां सः विशेषः इत्यस्तु। अस्यां विद्यायां तु हानमात्रं वर्तते, अन्येन स्वीकारस्तु नास्ति इति कल्प्यताम्। अपि च आत्मकर्तृकं सुकृतदुष्कृतयोर्हानं, परकर्तृकं तु उपायनं, तयोः असत्य आवश्यकभावे कथं हानेन उपायनम् आक्षिप्येत? तदेव आक्षेपेणापि न प्राप्तुं शक्यते। आत्मकर्तृकं सुकृतदुष्कृतयोर्हानं, परकर्तृकं तु उपायनं, तयोः असत्य आवश्यकभावे, आवश्यकभावः आवश्यकत्वं नास्ति। आवश्यकभावो नाम आवश्यकत्वम्, आवश्यकस्य भावः आवश्यकभावः, आवश्यकत्वम्, आवश्यकत्वे असति कथं हानेन उपायनम् आक्षिप्येत? आक्षेपेणापि न लभ्यते। तस्मात् असन्निपातः हानौ उपायनस्य इत्यस्यां प्राप्तौ पठति हानौ तु इति। हानौ तु एतस्यां केवलायामपि श्रूयमाणायाम् उपायनं सन्निपतितुमर्हति। कुतः? तच्छेषत्वात्। हानशब्दशेषो हि उपायनशब्दः समधिगतः कौशीतकीरहस्ये। कौशीतक्युपनिषदि
हानशब्दशेषत्वेन उपायनशब्दः समधिगतो वर्तते। तस्मात् अन्यत्र केवलहानशब्दश्रवणेऽपि उपायनानुवृत्तिः विद्यान्तरेऽपि इति। अत्र कः विशेषः? विद्यान्तरेऽपि विद्यैक्यं मास्तु, उपासनयोः ऐक्यं विनापि अत्र उपसंहारो भवति इति। कथम् एवं चिन्त्यते, कथम् एवं निर्णयः कर्तव्यः इत्युक्ते, उपासनं यत्किमपि वा भवतु अथवा तत्त्वज्ञानमपि वा भवतु, तत्र सुकृतदुष्कृतयोर्हानम् इति यत्र श्रूयते सुकृतदुष्कृतहानस्य वाक्यशेषः। सुकृतदुष्कृतयोर्हानम् इति श्रुतं वा न वा तावदेव चिन्तनीयम्। इदं तु ब्रह्मलोकगामिनां कृते श्रूयते, तत्त्वसाक्षात्कारवतामपि श्रूयते, अन्येषां न भवति। इदानीं स्वर्गं गच्छति इति मन्यतां, स्वर्गं गच्छति इत्युक्ते स्वर्गं गच्छति तावदेव, अन्येषां पुण्यानां पापानां च क्षयो न भवति। तर्हि पुण्यपापयोः क्षयः यत्र यत्र श्रुतः, यस्य विद्यायाः विद्यायाः कृते श्रुतः, सा निर्गुणविद्या भवतु सगुणविद्या वा भवतु, एकं श्रुतं चेत् अन्यदपि उपसंहर्तव्यं स्तुत्यर्थम्। हानौ तु एतस्यां केवलायामपि श्रूयमाणायाम् उपायनं सन्निपतितुमर्हति तच्छेषत्वात्। हानशब्दशेषो ह्युपायनशब्दः समधिगतः कौशीतकीरहस्ये। अत्र हानौ तु उपायनशब्दशेषत्वात् इति शब्दशब्दः प्रयुक्तः। वस्तुगत्या किं वक्तव्यमासीत्? हानौ श्रूयमाणायाम् उपायनमपि उपसंहर्तव्यम् इति खलु वक्तव्यम्। अर्थस्य किल उपसंहारः अपेक्षते? शब्दस्य इति कुतः उक्तम् इत्युक्ते, तत्र एतत् सूचनाय इति। वस्तुगत्या अत्र अर्थो नास्ति इत्युक्ते स्तुत्यर्थमेव खलु। स्तुत्यर्थमयं शब्दः, अर्थवादात्मकं वाक्यं, तदेव अपेक्षते। वस्तुगत्या अन्येन उपायनं भवति वा, अन्यकर्तृकम् उपायनम्, अनेन त्यक्तं पापम् अन्येन स्वीक्रियते न वा इति तु न आवश्यकम्। अन्येन न स्वीक्रियते, अन्येन स्वीकर्तुं न शक्यते। एतदीयं पुण्यं वा पापं वा अन्येन स्वीकर्तुं न शक्यते। अतः अर्थस्य सम्बन्धो नास्ति, अर्थानुगतिर्नास्ति। परन्तु स्तुत्यर्थं सः शब्दः प्रयोक्तव्यः, सः शब्दः अपेक्षते। शब्दमात्रेण तत्र अर्थोपस्थितौ अर्थस्य योग्यतां वा अयोग्यतां वा अपरीक्ष्यैव स्तुतिप्रतीतिर्भवति। अर्थस्तु योग्यः वक्तव्यः इति अन्यते तत् लक्षणया, परन्तु स्तुतिप्रतीत्यर्थम् अर्थोपस्थितिमात्रम् अपेक्षते। अर्थोपस्थित्यर्थं शब्द एव अपेक्षते, वस्तुगत्या अर्थः अपेक्षते इति नास्ति। वस्तुतः अर्थं विनापि अर्थोपस्थितिर्भवति शब्दे सति। तस्मात् शब्दस्यैव प्राधान्यम् इति कृत्वा उपायनशब्दशेषत्वादिति शब्दशब्दः प्रयुक्तः सूत्रकारेण इति बोद्धव्यम्। हानशब्दशेषो ह्युपायनशब्दः समधिगतः कौशीतकीरहस्ये। तस्मादन्यत्र केवलहानशब्दश्रवणेऽपि उपायनशब्दस्य अनुवृत्तिः अपेक्षते। यदुक्तम् अश्रवणात् विद्यान्तरगोचरत्वात् अनावश्यकत्वाच्च असन्निपातः इति। विद्यान्तरे इदं न श्रूयते, तत्र अपेक्षापि नास्ति। विद्यान्तरञ्च तत् अस्यां विद्यायां भवतु अन्यस्यां विद्यायां मास्तु इत्यपि चिन्तयितुं शक्यते इति स्थिते किमर्थम् उपसंहारः इति चेत् तदुच्यते। भवेदेषा व्यवस्थोक्तिः। व्यवस्था नाम यत्र श्रुतं तत्रैव अन्यत्र नास्ति इति व्यवस्था इयं स्यात्। यद्यनुष्ठेयं किञ्चित् अन्यत्र श्रुतम् अन्यत्र निनीष्येत। अत्र अनुष्ठेयः कश्चन अंशः अत्र उक्तः स्यात् चेत् आवश्यकं वा न वा इत्येतत् चिन्तयितुं शक्यते। भवता किमुक्तं? त्यागस्तु उपायनं विनापि सम्भवति। अन्यकर्तृकम् उपायनं विनापि एतत्कर्तृकः त्यागस्तु सम्भवति किल इत्युक्तम्। एतादृशी चिन्ता तत्रैव कर्तुं शक्यते यदि अत्र वस्तुगत्या त्यागो वा अन्यकर्तृक उपायनं वा अनुष्ठेयत्वेन विवक्षितं स्यात्। ब्रह्मलोकगमनात् पूर्वम् अनेन पुण्यपापे त्यक्तव्ये अथवा निर्गुणसाक्षात्कार उत्तरं त्यक्तव्ये इति
एतत् कर्तृकं किञ्चित् अनुष्ठानम् अत्र उच्यते वा नोच्यते एवमेव अन्यकर्तृकं स्वीकारः अन्यकर्तृकस्वीकारोपि अनुष्ठेयत्वेन नोच्यते अनुष्ठानस्य असम्भवादेव अतः एतादृशचिन्तनम् अत्र न सम्भवति न त्विह हानम् उपायनं वा अनुष्ठेयत्वेन सङ्कीर्त्यते विद्यास्तुत्यर्थं त्वनयोः सङ्कीर्तनं विद्यास्तुत्यर्थं कः अभिप्रायः इत्थं महाभागा विद्या एतादृशी महत्त्वपूर्णा वर्तते यत् तत्सामर्थ्यात् अस्य विदुषः सुकृतदुष्कृते संसारकारणभूते विधूयेते न चास्य सुहृद्विषत्सु निवेशिते इति ते चास्य सुहृद्विषत्सु निवेशिते इति ते अनेन ये पुण्यपापे निविशेते इति सत्यं निविशेते ये चास्य ते चास्य सुहृत्सु दिशत्सु च निविशेते इति स्तुत्यर्थे चास्मिन् संकीर्तने हानानन्तरभावित्वेन उपायनस्य क्वचित् श्रुतत्वाद् अन्यत्रापि हानश्रुतौ उपायनानुवृत्तिं मन्यते स्तुतिप्रकर्षलाभाय इतः स्तुतिप्रकर्षो लभ्यते उपायनम् आनं श्रुतम् उपायनं सङ्गृह्यते न केवलम् अयं त्यजति अन्ये स्वीकुर्वन्ति च इत्युक्त्वा उच्यते चेत् स्तुतिप्रकर्षः लभ्यते यथा व्यर्थं न भवति अन्यः स्वीकरोति खलु अतः इति किञ्चित् केनचित् रूपेण तत्र स्तुतिप्रकर्षः प्राप्तुं शक्यते प्रसिद्धा च अर्थवादान्तरापेक्षा अर्थवादान्तरप्रवृत्तिः एकविंशो वा इतोसा वादित्यः इत्येवमादिषु कथं हि इह एकविंशता आदित्यस्य एकविंशता आदित्यस्य अभिधीयेत अनपेक्ष्यमाणे अर्थवादान्तरे 12 मासाः 5 ऋतवः 3 इमे लोकाः असावादित्यः एकविंशः इत्येतस्मिन् तथा दृष्टुभौ भवतः सेन्द्रियत्वाय इत्येवमादिषु आदिवादेषु इन्द्रियं वै दृष्टुप् इत्येवमाद्यर्थवादान्तरापेक्षा दृश्यते किमुक्तम् इत्युक्ते एकत्र पठितस्य अर्थवादस्य अन्यत्र पठित अर्थवादस्य अपेक्षा बहुत्र दृश्यते अतः इदं नूतनं नास्ति एकत्र अर्थवादः एकः पठितः तस्य अर्थवादस्य अर्थनिर्णयाय नाम अर्थवादेन किमुक्तम् इति वक्तव्यं खलु आदौ अर्थवादवाक्यं तु अन्ततो गत्वा लक्षणया प्राशस्त्यपरं भवतु नाम तथापि अर्थवादवाक्येन किमुक्तम् इति तु ज्ञातव्यं तन्निर्णयाय कदाचित् अर्थवादान्तरापेक्षा भवति समानविद्याप्रकरणे किम् अर्थवादः कः उक्तः ओ एवम् उक्तं वा तद् उभयं योज्यते एवञ्च अर्थवादयोः एकवाक्यता इत्यपि सम्भवति इति वर्ण्यते उदाहरणद्वयं दत्तं पश्यन्तु एकविंशो वा इतो असौ आदित्यः इत्येवमादिषु तत्र कथं हि इह एकविंशति अत्र इयं संख्या कथम् आगता आदित्यस्य अभिधीयते आदित्यस्य एकविंशतित्वं कथम् अभिधीयते इत्युक्ते अर्थवादान्तरे वर्तते 12 मासाः 5 ऋतवः 3 इमे लोकाः असौ आदित्यः एकविंशः इति तत्र एवं रूपेण एकविंशति संख्या सम्पादनीया इत्युक्तम् एकमुदाहरणम् अन्यत्र तथा त्रिष्टुभौ भवतः सेन्द्रियत्वाय इत्येवमादिषु इन्द्रियं वै त्रिष्टुभ इत्येवमाद्यर्थवादान्तरापेक्षी त्रिष्टुप् इत्यनेन किमुक्तम् इति अन्यत्र उक्तम् एवं रीत्या अर्थवादान्तरोक्तम् आदाय अर्थवादान्तरस्य तात्पर्यं निर्णीयते इत्यस्ति तदेव अत्रापि कर्तव्यम् तेन किं भवति विद्यास्तुतिप्रकर्षो लभ्यते विद्यास्तुत्यर्थत्वाच्च अस्य उपायनवादस्य कथम् अन्यदीये सुकृतदुष्कृते अन्यैरुपेयेते इति न अतीव अभिनिवेष्टव्यम् इति केवलं स्तुतिः खलु इयं तस्मात् अन्यदीये सुकृतदुष्कृते अन्यैः कथम् उपेयेते अन्येन कथं प्राप्तुं शक्येते इति युक्तिमूलकं चोद्यं नावश्यकं तत्र अभिनिवेशो नावश्यकः केवलम् उक्तं तावदेव तत्र तात्पर्यं नास्ति इति एवञ्च अर्थवादश्चेदपि अन्यत्र उच्यमानम् उपसंहर्तव्यम् इति एकः न्यायः अनेन उच्यते तत्र अन्यत्रापि इदं योजयितुं शक्यते अत्र विद्याभेदे सत्यपि
एतदुपरि लाघवतर्कः न प्रवर्तते वा? कः लाघवतर्कः? इत्युक्ते उपसंहारः क्रियते चेत् गौरवम्, उपसंहारं विनापि स्तुति सम्भवे, उपसंहारो नापेक्षते इति। न, तथा न। स्तुतिप्रकर्षो भवति खलु, स्तुतिप्रकर्षाय उपसंहारः कर्तुं शक्यते, तदानीं गौरवम् इति न वक्तुं शक्यते। तदा यथा तावत्तु वक्तव्यम् अर्थवादस्य तावदेव खलु, तावन्मात्रं अपेक्षते इति नास्ति। न, स्तुतिप्रकर्षः इत्यनेन किं भवति, अर्थवादः इत्युक्ते अर्थवादस्य यद्यपि स्तुतावेव तात्पर्यमित्युच्यते तथापि तस्य उपयोगः तावन्मात्रं न। मीमांसायां कथं निर्णीतमित्युक्ते अर्थवादवाक्येन प्राशस्त्यं ज्ञात्वा यदा अनुष्ठीयते तदा कर्मफले कश्चित् अतिशयो भवति इति अङ्गीकृतम्। इदं ज्ञायते वा? अस्ति। तथा च अर्थवादस्य एतेन महान् विशेषः अस्ति। अर्थवादस्तु तूष्णीमेवमेव यत्किञ्चित् जल्पनं पठ्यते इति न। यद्यपि अर्थवादेन अर्थवादवाक्यानि स्तुत्यर्थान्येव भवन्ति तथापि अस्य कर्मणः प्रकर्षः एतावान् वर्तते इति यद्यपि उच्यमानं सर्वं फलं न स्यात् तथापि अविद्यमानमपि फलं कदाचित् विद्यमानत्वेन श्राव्यते अर्थवादवाक्येन। तद् न विद्यते इति वयं जानीमः, तथापि अर्थवादवाक्येन एवम् उक्तमस्ति इति आलोचयितुं शक्यते खलु। तद् न विद्यतां, तत् फलं नास्ति तस्य, तथापि एवम् अर्थवादेन उक्तं वर्तते, एतादृशं फलं भवति इति अर्थवादेन उक्तं वर्तते इति ज्ञात्वा इत्यालोच्य कर्मानुष्ठाने कर्मफले कश्चित् अतिशयो वर्तते इत्यङ्गीकृतम्। एतेन किं भवति, यत्र तु अनेकानि अर्थवादवाक्यानि पठितानि तेषां वाक्यानाम् उपयोगो भवति, यत्र तु स्वल्पमेव पठितं तत्र तावदेव चिन्तयितुं शक्यते अस्माभिः। यत्र तु भूयांसः अर्थवादाः पठिताः तत्र तावद्भिः अर्थवादैः यद्यदुक्तं तत्सर्वम् आलोच्य केवलं चिन्तनमात्रम्, उपासनवदेव। इदमपि एकम् उपासनमेव। तत्र चिन्तनं कर्मानुष्ठानकाले एतादृशं फलमस्य वर्तते इति अर्थवादेन उक्तम् इत्यालोच्य कर्मणाम् अनुष्ठाने विद्यमाने एव फले कश्चित् अतिशयो भवति इति कल्पितमस्ति। अन्यथा अर्थवादवाक्यानाम् अन्ततो गत्वा सार्थक्यं न स्यात्। यतोहि कर्मणो माहात्म्यं विधिवाक्यादेव ज्ञातुं शक्यते खलु। प्ररोचनार्थमित्युक्ते प्ररोचनस्यापि अत्यन्तम् अपेक्षापि नास्ति। प्ररोचनं विनापि कश्चित् विधिवाक्ये श्रद्धावान् प्रवर्तते एव इति स्थिते इदम् अवगन्तुं शक्यते। अर्थवादानां बहवः उपयोगाः उक्ताः, तेषु मध्ये अयमेकः उपयोगः। अपि च इदं पश्यतु, तत्र अनेकेषां कर्मणां स्वर्गः फलमित्युच्यते। तर्हि स्वर्गरूपे फले उच्चावचभावः कल्पनीयः। एकमेव फलं बहूनां कर्मणां भवति, तर्हि फले उच्चावचभावः कथं कल्पनीयः इत्युक्ते तत्र वाक्यशेषः यदा भूयान् अर्थवादः वर्तते, भूयान् अर्थवादो वर्तते चेत् तत् फलम् अतिशयितम् इति अस्माभिः ऊहनीयम् इति। एवं रीत्या अर्थवादानाम् उपयोगः निर्णीतः मीमांसाशास्त्रे। तद्वदेव अत्रापि स्तुतिप्रकर्षः यदा लभ्यते तेन प्रकृष्टां स्तुतिम् आलोच्य यदा उपासनं क्रियते तर्हि फले अतिशयः इति अङ्गीकृतम्। अथवा प्रवृत्तिविशेषकरत्वं वा अधिकां स्तुतिं श्रुत्वा उत्साहातिशयो भवति, दृष्टमपि फलं। प्रवर्तकानां तत्र अधिकारिणां प्रवृत्तिविशेषो जायते। प्रवृत्तिविशेषकरत्वम् इत्येकः शब्दः। प्रवृत्तिविशेषं करोति, प्रवृत्तिविशेषं सम्पादयति, प्रवृत्तिविशेषः उत्साहेन प्रवृत्तिः तां सम्पादयति इत्यर्थः। तस्मात् उपसंहारः कर्तव्यः इति उपसंहारचिन्ता एका कृता। अनेन इदमपि एकं सूच्यते, यत्र विद्याभेदो वर्तते तत्रापि तत्र सुकृतदुष्कृतयोर्हानं तद्वाक्यशेषः इति कृत्वा सुकृतदुष्कृतयोर्हानं यत्र यत्र तत्र सर्वत्र उपसंहर्तव्यम् इत्युक्तम्। अर्थवादस्य स्तुते उपसंहारः कर्तव्यः इत्युक्तम्। एवं रीत्या विद्यैक्ये निर्णीते सति अर्थवादानाम् उपसंहारः कर्तव्यः इति अनेन सूच्यते, अनेन अधिकरणेन। शाण्डिल्यविद्यायां बृहदारण्यके केचन अर्थवादाः पठिताः, तस्या एव शाण्डिल्यविद्यायाः अन्ये केचन अर्थवादाः अन्यस्यां शाखायां पठिताः इति मन्यताम्।
तर्हि अर्थवादयोः उपसंहारः कर्तुं शक्यते कर्तव्यम् इत्येव सः अन्ततो गत्वा शब्दोपसंहारो भवति इति कुतः उच्यते अर्थो नास्ति इति न अर्थस्तु वास्तविको नास्ति इति कृत्वा शब्दोपसंहारः इत्युच्यते परन्तु विद्यैके सति इति नास्ति खलु विद्यान्तरेपि उपसंहारो भवति खलु विद्यान्तरेपि उपसंहारः उक्तश्चेत् विद्यैके सति कैमुतिकन्यायेन लभ्यते इति तदुक्तं मया विद्यान्तरेपि भवति किमुत विद्यैके सति न भवति एवं विद्यान्तरे विद्याभेदे सति सर्वत्र भवति इत्यपि न मन्तव्यं यस्याः कस्याचित् विद्यायाः यः कोऽपि अर्थवादः सर्वत्र गच्छति तथा न विद्याभेदे सत्यपि अत्र सुकृतदुष्कृतहानसम्बन्धिवाक्यशेषः इति कृत्वा अतः उक्तं तावदेव अन्यथा शाण्डिल्यविद्यायाः अर्थवादः दहरविद्यायाम् उपसंह्रियते इति न वक्तव्यम् अत्र किं जातं विद्याभेदे सति अर्थवादानाम् उपसंहारो न भवति इति पूर्वपक्षे प्राप्ते विद्याभेदे सत्यपि सुकृतदुष्कृतयोर्हानम् इति श्रुतं खलु तत्सम्बन्धी अयं वाक्यशेषः इति कृत्वा सुकृतदुष्कृतयोर्हानं यत्र कुत्रापि श्रुतं तत्र सर्वत्र उपसंहारः इति निर्णीतम् इति ज्ञातव्यम् इदानीं सूत्रं योजनीयं हानौ तु उपायनशब्दशेषत्वात् हानौ सत्याम् उपायनशब्दशेषत्वात् उपसंहर्तव्यम् विद्यान्तरे सति तत् शेषत्वं कथञ्चित् अवगम्यते चेत् उपसंहारो भवति कथञ्चित् अवगम्यते चेत् सर्वेषाम् अर्थवादानां साकल्येन उपसंहारो भवति इति ज्ञायते सत्यम् एवम् उपायनशब्दशेषत्वात् इति च शब्दशब्दं समुच्चारयन् स्तुत्यर्थमेव हानौ उपायनानुवृत्तिं सूचयति इदमेव मया उक्तं शब्दशब्दस्य कः उपयोगः सूत्रे इत्युक्ते स्तुत्यर्थमेव हानौ उपायनानुवृत्तिं सूचयति गुणोपसंहारविवक्षायां हि उपायनार्थस्यैव हानानुवृत्तिं ब्रूयात् अर्थस्य अर्थानुवृत्तिं ब्रूयात् यदि गुणोपसंहारः अत्र उक्तः स्यात् चेत् अत्र गुणोपसंहारो नास्ति किन्तु अर्थवाद उपसंहारः तस्मात् गुणोपसंहारविचारप्रसङ्गेन स्तुत्युपसंहारप्रदर्शनार्थमिदं सूत्रम् अत्र गुणोपसंहारो न किन्तु उपसंहारो वर्तते इति प्रसङ्गादिदं चिन्तितम् कुशाच्छन्दस्तुत्युपगानवदिति उपमोपादानम् उपमा उपादीयते अत्र कुशा छन्दः स्तुतिः उपगानम् इति चत्वारि स्थलानि दत्तानि एकैकम् उच्यते तद्यथा भाल्लवीनां कुशाः वानस्पत्यास्थः ता मा पात इत्येतस्मिन् निगमे कुशानाम् अविशेषेण वनस्पतियोनित्वेन श्रवणे शाट्यायनिनाम् औदुम्बराः कुशाः इति विशेषवचनात् औदुम्बर्यः कुशाः आश्रीयन्ते इति एकं कुशा इत्यस्य तात्पर्यम् उच्यते कुशाः इत्युक्ते अत्र स्त्रीलिङ्गशब्दः कुशाः तत् किं भवति उद्गातॄणां सोमयागे उद्गातारः यदा गानं कुर्वन्ति तदा स्तोत्रीयसङ्ख्यागणनाय किञ्चित् समीपे काष्ठविशेषं स्थापयन्ति समित्काष्ठं स्थापयन्ति तेषां कुशा इति नाम तत्र वानस्पत्याः कुशाः स्वीकर्तव्याः इत्युक्तं कुशाः इत्युक्ते दर्भाः नोच्यन्ते स्त्रीलिङ्गशब्देन अत्र दर्भा नोच्यते दर्भा तृणं नोच्यते किन्तु काष्ठम् उच्यते तत् कथं ज्ञायते वानस्पत्याः इत्युक्तं वनस्पति इत्युक्ते वृक्षः तस्मात् तत्र तन्निर्मिताः अत्र कुशाः स्वीकर्तव्याः इति सङ्ख्यागणनाय स्तोत्रकाले सङ्ख्यागणनार्थं तत्र स्थापयन्ति पुरस्तात् खण्डं खण्डं कृत्वा लघु लघु खण्डं कृत्वा ते उद्गातारः पुरतः स्थापयन्ति कतिवारं जातं त्रिवारं जातं वा इत्यादि गणनाय कुर्वन्ति तत्र उपयुज्यमानाः कुशाः वानस्पत्याः इत्युक्तं परन्तु तद् निर्णयो न भवति निर्णयार्थं किं कर्तव्यं शाखान्तरं द्रष्टव्यं तदानीं शाखान्तरे वर्तते शाट्यायनिनां शाखायां वर्तते औदुम्बराः कुशाः इति विशेषवचनात् औदुम्बर्यः कुशाः आश्रीयन्ते एवञ्च किं जातमनेन इत्युक्ते शाखान्तरे श्रुतस्य विशेषः शाखान्तरे अस्ति चेत् तत् सङ्गृह्यते इति उक्तं तावदेव यथा च क्वचित्
देवासुरच्छन्दसाम् अविशेषेण पौर्वापर्यप्रसङ्गे देवच्छन्दांसि पूर्वाणि इति पैङ्ग्याम्नानात् प्रतीयते। कुशात् छन्दः, छन्दः इत्युक्ते छन्दोविशेषः। तत्र छन्दसां मध्ये देवच्छन्दः आसुरच्छन्दः इत्यादिकं वर्तते। तत्र अक्षरनियमः यत्र समान अक्षराणि समानाक्षराः पादाः भवन्ति, विषमाक्षराः पादाः भवन्ति इत्यादिना देवच्छन्दः असुरच्छन्दः इत्यादि व्यवहारः उच्यते वर्तते। क्वचित् देवासुरच्छन्दसाम् अविशेषेण पौर्वापर्यप्रसङ्गे कस्य प्रथमतः पाठः इत्यपेक्षायां किं पूर्वं किमुत्तरम् इत्यपेक्षायां देवच्छन्दांसि पूर्वाणि इति शाखान्तरे विद्यमानं वाक्यमादाय शाखान्तरे सामान्यवचनं यदस्ति तस्य विशेषतात्पर्यं निर्णीयते इति तत्र द्वितीयं छन्दः इत्यस्य अर्थः पैङ्ग्याम्नानात् प्रतीयते। इतः परं कुशात् छन्दस्तुतिः, स्तुतिः इत्यस्य तात्पर्यं यथा च षोडशी स्तोत्रे केषाञ्चित् काल अविशेषप्राप्तौ, तत्र कालविशेषो न ज्ञायते। षोडशी स्तोत्रं कदा कर्तव्यम् इति तु कालविशेषो न ज्ञायते इत्यस्यां स्थितौ एकस्यां शाखायां नोक्तं। तदा शाखान्तरे वचनं वर्तते समयाद्विषिते सूर्ये इत्यार्चश्रुतेः। आर्चश्रुतिः ऋग्वेदश्रुतिः, तया श्रुत्या कालविशेषप्रतिपत्तिः जायते। कुशाच्छन्दस्तुतिः उपगानं चतुर्थं, तस्य वर्णनं यथैव च अविशेषेण उपगानं केचित् समामनन्ति विशेषेण भाल्लविनः। उपगानं नाम किं भवति? सहकारिगानं, सहकारिणां गानं। तत्र केचित् सहकारं कुर्वन्ति इति मन्यताम्। उद्गातार एव गानं कुर्वन्ति, ते एव गानकर्तारः ते एव। तैः सह केचित् कदाचित् उपगानं कुर्वन्ति। तत् कैः कर्तव्यं, के कुर्वन्ति इति उच्यते। इदम् उपगानम् अविशेषेण उपगानं केचित् समामनन्ति विशेषेण भाल्लविनः। भाल्लविनः तत्र विशेषं वदन्ति। तत्र होतारः, अध्वर्युः इत्यादि होतृगणीय तत्र वाक्यं द्रष्टव्यं। के उपगानं कर्तुमर्हन्ति इति तत्र निर्णयो वर्तते इति। ऋत्विज उपगायन्ति इति अविशेषश्रुतिः। के ऋत्विजः इति वक्तव्यं खलु। ऋत्विजः इत्युक्ते उद्गातभिन्नाः ऋत्विजः इत्यर्थः। तर्हि ते के इति तु अपेक्षायाम् अत्र अस्ति न अध्वर्युरुपगायेत्। अध्वर्युव्यतिरिक्तम् इति निर्णयः क्रियते जातं। न अध्वर्युरुपगायेत् इति अध्वर्योः उपगाननिषेधो वर्तते। यदि किञ्चित् साहाय्यार्थम् उपगानं कर्तव्यं तर्हि केन कर्तव्यम् इत्युक्ते ये जानन्ति ते सर्वे कर्तुमर्हन्ति इति न, अध्वर्युना न कर्तव्यं। न अध्वर्युरुपगायेत् इति विशेषवचनवशात् तत्र अध्वर्युव्यतिरिक्तैः ऋत्विग्भिः उपगानं सत्याम् अपेक्षायां कर्तुं शक्यते इति निर्णयो भवति। इदं शाखान्तरवचनेन निर्णयः इत्यस्य उदाहरणम्। श्रुत्यन्तरकृतं हि विशेषं श्रुत्यन्तरे अनभ्युपगच्छतः सर्वत्रैव विकल्पः स्यात् इति। यदि श्रुत्यन्तरकृतविशेषानुसारेण श्रुत्यन्तरगतं यदि न निर्णीयेत तर्हि विकल्प एव पर्यवसानं स्यात्। यतः विकल्पो मा भूत् इति कृत्वा श्रुत्यन्तरसामान्यवचनं श्रुत्यन्तरे विद्यमानं सामान्यवचनं श्रुत्यन्तरगतेन विशेषवचनेन उपसंह्रियते इति यदि स्वीक्रियते तर्हि विकल्पो वारयितुं शक्यते, अन्यथा विकल्प एव स्यात्। तन्मा भूत् इत्येतदर्थम् एवं शाखान्तरगतं स्वीकर्तव्यम् इति। एवं स च अन्याय्यः सत्याङ्गतौ तदुक्तं द्वादशलक्षण्याम् अपि तु वाक्यशेषत्वात् इतरपर्युदासः स्यात् प्रतिषेधे विकल्पः स्यादिति। पर्युदासाधिकरणे सूत्रम्। अपि तु वाक्यशेषत्वात् इतरपर्युदासः स्यात् प्रतिषेधे विकल्पः स्यात्। पर्युदासस्थलं प्रतिषेधस्थलं च किम् इति अनेन सूत्रेण निष्कृष्टं कृतमस्ति। तत्रैव तस्य विचारस्तु तत्रैव अस्ति। एतावता एतदधिकरणं न समाप्तम्, एकं वर्णकं समाप्तम्।
इतः परं वर्णकान्तरम् अथवा इति वर्णकान्तरं कुतः आरभ्यते इत्युक्ते यद्यपि इदानीम् उपसंहारनिरूपणं कृतं परन्तु उपसंहारं कर्तुम् अत्र स्तुत्युपसंहारं कर्तुं ये दृष्टान्ताः दत्ताः तेषां तथा स्वारस्यं न भवति अस्मिन् विषये। इदं किं जातं शाखान्तरे विद्यमानं सामान्यवचनं शाखान्तरे विद्यमानेन विशेषवचनेन निर्णीयते इत्युक्तं तावदेव। दार्ष्टान्तिकं तु कथमासीत् एकत्र हानं श्रुतम् उपायनं तु न श्रुतम् इत्यस्यां दशायाम् उपायनं सङ्ग्राह्यं न वा इत्यपेक्षायाम् उपायनमपि सङ्ग्राह्यम् इत्युक्तं। तर्हि सामान्यवचनं विशेषेण निर्णीयते इति तु अत्र नास्ति दार्ष्टान्तिके नास्त्येव। दृष्टान्ते तु यानि उपमाः याः दत्ताः तत्र सर्वत्रापि सामान्यवचनं शाखान्तरगतेन विशेषवचनेन निर्णीयते इति अस्ति। तर्हि दृष्टान्तदार्ष्टान्तिकयोः तथा सामञ्जस्यं न पश्यामः। किं कर्तव्यम् इत्युक्ते कथञ्चित् कर्तव्यं। सामान्यवचनम् इत्युक्ते उपायनरहितं वचनं सामान्यवचनम् इति स्वीकृत्य योजनीयम्, अन्या गतिर् नास्ति। सूत्रं योजनीयं चेत् कथञ्चित् योजनीयं। यत्र हानमात्रं श्रुतम् उपायनं न श्रुतम् इति यत् स्थलं वर्तते इदं सामान्यस्थलम् इति। नाम उपायनशून्यं स्थलं सामान्यस्थलम्, उपायनसहितं स्थलं विशेषस्थलम् इत्येवं स्वीकृत्य सामान्यविशेषभावं पुरस्कृत्य तत्र एताः उपमाः तत्र योजयितुं शक्याः भवन्ति। न शक्यते इति न, किञ्चिदिव अस्वारस्यं प्राप्तम्। अतः विचारान्तरं, परन्तु अयं विचारस्तु आवश्यकः एव इति कृत्वा अयं विचारः तु न त्यज्यते। सूत्रयोजनं न सम्भवति इत्यपि न, भवतु सम्भवन्मात्रेण सः विचारः कृतः। इतः परम् अग्रे कश्चन विचारान्तरं क्रियते, तत्रापि विचारे महत् किमपि स्वारस्यं नास्ति, परन्तु सूत्रं योजयितुं शक्यते। सर्वथापि प्रसङ्गादेव विचारद्वयमपि इदम्। अस्मिन् अधिकरणे वर्णकद्वयमपि प्रासङ्गिकमेव, यतः गुणोपसंहारस्तु उभयत्रापि नास्ति। उपसंहारो वर्तते इत्येतावन्मात्रेण। इदानीं द्वितीयवर्णकं यदुच्यते तत्र उपसंहारे एव नास्ति, उपसंहारोऽपि नास्ति, परन्तु सामान्यस्य विशेषे निर्णयः, विशेषमादाय निर्णयः इति तु वर्तते। तर्हि कथं प्रसङ्गादिदम् अधिकरणम् अस्मिन् पादे आगतम् इत्येव वक्तव्यं। द्वितीयवर्णकं यदा पश्यामः तर्हि तत्र गुणोपसंहारोऽपि नास्ति, उपसंहारोऽपि नास्ति, किमपि नास्ति। तर्हि अत्यन्तं प्रसङ्गादेव इति प्रसङ्गात् अधिकरणमिति वक्तव्यं खलु इत्युक्ते पूर्वमपि प्रसङ्गादेव, पूर्ववर्णकमपि प्रसङ्गादेव। अस्तु, अत्र इदानीं चिन्ता का इति उच्यते। किम् अनेन विधूननशब्देन सुकृतदुष्कृतयोर्हानम् अभिधीयते किं वा अर्थान्तरम् इति विचारः। अयं विचारः अत्र स्थापितः। विधूननम् इत्युक्तं, विधूननम् इत्यस्य अर्थः कः इति चिन्ता क्रियते। विधूननम् इत्यस्य यथाश्रुतार्थं पश्यामश्चेत् कम्पनम् इति अर्थः लभ्यते धून्यकम्पने इति स्मरणात्। तत्र च एवं प्रापयितव्यं न हानं विधूननम् अभिधीयते। विधूननम् इत्यनेन हानं नोच्यते, किन्तु कम्पनमुच्यते धून्यकम्पने इति स्मरणात्। दूधूयन्ते ध्वजाग्राणि इति च वायुना चाल्यमानेषु ध्वजाग्रेषु प्रयोगदर्शनात्। लोके प्रयोगोऽपि तथैव अस्ति। वायुना ध्वजस्य अग्रं यदा चाल्यते तदा दोधूयन्ते ध्वजाग्राणि इति प्रयोगः भवति, कवेः प्रयोगः। तस्मात् चालनं विधूननम् अभिधीयते। चालनं तु सुकृतदुष्कृतयोः कञ्चित् कालं फलप्रतिबन्धनात् इति। एवञ्च अत्र हानं नोच्यते, त्यागो नोच्यते, किन्तु चालनमात्रमुच्यते। चालनं नाम किम् इत्युक्ते किञ्चित् कालं फलं नारभते इति। फलारम्भं विना किञ्चित् कालं स्थितिमात्रम् अत्र उच्यते इत्येवं पूर्वपक्षं प्रापय्य, एवं प्रापय्य प्रतिवक्तव्यं, समाधानं वक्तव्यं। किं हानमेव एष विधूननशब्दो वर्तितुं, हानावेव एष विधूननशब्दो वर्तितुमर्हति। अयं विधूननशब्दः हानम् इत्यर्थे एव अत्र वर्तते। उपायनशब्दशेषत्वात्, उपायनशब्दस्य शेषः खलु अयं। तस्मात् उपायनं नाम अन्यस्य अन्यदीयस्वीकारः, अन्येन स्वीकारः। तर्हि
अयं त्यजति चेदेव खलु अन्येन स्वीकर्तुं शक्यते। एवं कम्पनं कृतं चेत् स्वीकर्तुं न शक्यते। त्यागपर्यन्तं पर्यवसायी कम्पनं भवेत्। अश्वैव रोमाणि इत्यत्र यद्यपि अश्वस्तु कम्पनमेव करोति, परन्तु कम्पनस्य फलं किम् इत्युक्ते रोमाणां त्याग एव। एवञ्च त्यागपर्यन्तं कम्पनम् अत्र उच्यते इति यदा उच्यते अन्ततो गत्वा त्यागे पर्यवसानं भवति इति वक्तव्यं। तच्च आवश्यकं। कुतः? अन्यथा उपायनशब्दशेषत्वं न घटते। अन्येन स्वीकर्तव्यं चेत् यद्यपि स्तुत्यर्थमुच्यते तथापि वाच्यार्थो वक्तव्यः खलु प्रथमतः, अनन्तरं स्तुत्यर्थमित्युच्यताम्। तदा वाच्यार्थवर्णनकाले इयं युक्तिः लभ्यते। अन्येन स्वीकर्तव्यं चेत् अनेन त्यक्तव्यम् इति। तस्मात् त्याग एव अत्र विधूननं विवक्षितं। न हि परपरिग्रहभूतयोः सुकृतदुष्कृतयोः अप्रहीणयोः परैरुपायनं सम्भवति। पश्यन्तु, परपरिग्रहभूतयोः सुकृतदुष्कृतयोः परेण परिग्राह्ययोः इत्यर्थः। परपरिग्रहभूतयोः, परिगृह्यते इति परिग्रहः, परिग्रहभूतयोः इत्युक्तं परिगृह्यते इति परिग्रहः इति कर्मव्युत्पत्तिं कृत्वा अनन्तरं वक्तव्यं। तदा परिगृह्यमाणयोः इत्यर्थो लभ्यते। सुकृतदुष्कृतयोः अप्रहीणयोः परैरुपायनं सम्भवति वा? न सम्भवति, न हि सम्भवति। यद्यपि इदं परगीययोः सुकृतदुष्कृतयोः परैरुपायनं न अञ्जसं सम्भाव्यते, तथापि तत् संकीर्तनात् तावत् तदानुगुण्येन हानमेव विधूननं नाम इति निर्णेतुं शक्यते इति। किमुक्तं? यद्यपि इदं मुख्यत्यागो वा मुख्यस्वीकारो वा न भवति, अत्र तत्र वाच्यार्थो नास्ति, न विवक्षितः, स्तुत्यर्थमेव उच्यते, तथापि यथाश्रुतार्थमादाय निर्णयस्तु कश्चन कर्तुं शक्यते इति। यथाश्रुतार्थमादाय निर्णयः एवं बहुत्र अस्ति। तात्पर्यार्थस्तु सः न, निर्णयाय यथाश्रुतार्थः स्वीक्रियते, तात्पर्यार्थस्तु अन्य एव। निर्णयकाले यथाश्रुतार्थस्य उपयोगो भवति। क्वचिच्च इदं विधूननसन्निधौ उपायनं श्रूयमाणं कुशाच्छन्दस्तुत्युपगानवत् विधूननश्रुत्या सर्वत्रापेक्ष्यमाणं सार्वत्रिकं निर्णयकारणं सम्पद्यते इति। क्वचिच्च इदं विधूननसन्निधौ उपायनं श्रूयमाणं कुशाच्छन्दस्तुत्युपगानवत्। तत्र इदानीं दृष्टान्तः सम्यक् वर्तते। यत्र एकत्र सामान्यतः श्रुतं तस्य विशेषस्तु अन्यत्र ज्ञायते। निर्णयो न भवति एकत्र। हानमित्यनेन तत्र विधूननम् इत्युक्ते केवलं चालनमात्रम् इति श्रुतं। तद् त्यागपर्यन्तं चालनम् इति तु तत्र न ज्ञायते, इत्युक्ते श्रुत्यन्तरेण निर्णीयते। विधूननश्रुत्या सर्वत्र अपेक्षमाणं सार्वत्रिकं निर्णयकारणं सम्पद्यते। न च चालनं ध्वजाग्रवत् सुकृतदुष्कृतयोर्मुख्यं सम्भवति अद्रव्यत्वात्। यतः मुख्यं चालनमत्र न सम्भवति, तस्मात् अवश्यं गौणार्थ एव वक्तव्यः इति स्थिते अत्र क्लेशो नास्ति इति। ध्वजाग्रस्य यथा मुख्यं चालनं तथा सुकृतदुष्कृतयोः मुख्यं चालनं सम्भवति वा? तस्मात् मुख्यार्थस्तु सर्वैरपि त्यक्तव्य एव इति निर्णीतं। तस्मात् मुख्यार्थे अभिनिवेशो न कर्तव्यः इति। अश्वश्च रोमाणि विधुन्वानः त्यजन् रजस्सहैव तेन रोमाण्यपि जीर्णानि शातयति इति। अश्वैव रोमाणि विधूय पापम् इति च ब्राह्मणम्। अश्वः रोमाणि त्यजन् रजस्सहैव तेन रोमाण्यपि जीर्णानि शातयति। रजसा सह संकीर्णानि रोमाणि जीर्णानि भवन्ति, शातयति नाशयति। तस्मात् अत्रापि नाश एव विवक्षितः। अन्ततो गत्वा त्यागोऽपि न, नाशो विवक्षितः। पुण्यपापयोर्नाशः, त्यागोऽपि न। अस्य त्यागः अन्यस्य स्वीकारः इत्यपि न, नाशो विवक्षितः तावदेव। अनेकार्थत्वाच्च धातूनां न स्मरणविरोधः इति। वस्तुगत्या धातूनाम् अनेकार्थत्वात् अत्र लक्षणा वक्तव्या इत्यपि नास्ति। प्रयोगो वर्तते चेत् तदनुसारेण सोऽप्यर्थः स्वीक्रियते इति। अधिकरणं समाप्तम्।
साम्पराये तर्तव्याभावात् दृष्टान्तयोजनं कथं कर्तव्यं? दृष्टान्तयोजनं सामान्यतः श्रुतस्य अन्यत्र श्रुतं विशेषमादाय योजनम् इति। अन्यत्र उपायन शेषत्वेन हानं श्रुतं, कुत्रचित् हानमात्रं श्रुतं, अन्यत्र उपायन शेषत्वेन हानं श्रुतं। वस्तुगत्या पूर्ववर्णकेपि तथैव योजनीयं। सामान्यश्रवणं नाम हानमात्रस्य श्रवणम्, अन्यत्र तु उपायन शेषत्वेन हानस्य श्रवणम्, अयं विशेषः। अत्रापि तथैव एकत्र हानं श्रुतमिति कृत्वा तत्र नाम हानं श्रुतमिति न, विधूननशब्दः श्रुतः। विधूननशब्दस्य वाच्यार्थसन्देहो भवति, तर्हि निर्णयो न भवति। निर्णयस्तु श्रुत्यन्तर्गतमादाय निर्णयः सम्भवति इति। नाम सामान्यशास्त्रस्य विशेषशास्त्रोपसंहारेण यथा अर्थः निर्णीयते तथा एवम् अत्र वाक्यार्थनिर्णयोऽपि तथैव कर्तव्यः इति। तद्वस्तुगत्या सामान्यशास्त्रस्य विशेषेण उपसंहारः इति किमपि नूतनं न। अत्र कः विशेषः इत्युक्ते अस्मिन् पादे अस्य निवेशस्य किं प्रयोजनम् इत्युक्ते शाखान्तर्गतस्य आदाय निर्णयः इति, अयं विशेषः। तत्रैव श्रुतं सामान्यवचनं तत्रैव श्रुतं विशेषमादाय निर्णीयते इति तु बहुत्र सम्भवति। पुरोडाशं चतुर्धा करोति, आग्नेयं चतुर्धा करोति इत्यत्रापि। परन्तु शाखान्तर्गतमादायापि निर्णयो भवति इति विशेषः अत्र उच्यते। तथैव खलु अस्मिन् पादे शाखान्तर्गतम् आदाय चिन्तनं सर्वत्र सम्भवति इति अस्ति। साम्पराये तर्तव्याभावा तथा ह्यन्ये देवयानेन पथा पर्यङ्कस्थं ब्रह्म अभिप्रस्थितस्य व्यध्वनि सुकृतदुष्कृतयोर्वियोगं कौशीतकिनः पर्यङ्कविद्यायाम् आमनन्ति। कौशीतक्याम् उपनिषदि पर्यङ्कविद्या इति वर्तते। पर्यङ्कविद्याय नाम काचन उपासना। तत्र पर्यङ्कस्थत्वेन हिरण्यगर्भस्य उपासनं ब्रह्मणः इत्येव भवतु, ब्रह्मणः उपासनं विहितं वर्तते। अस्य उपासनस्य ब्रह्मलोकप्राप्तिः फलम्। अतः पर्यङ्कविद्या इत्युच्यते। पर्यङ्कस्थत्वेन ब्रह्मणः उपासनम् अत्र विवक्षितम् इति कृत्वा पर्यङ्कविद्या इति उच्यते। तत्र देवयानेन पथा पर्यङ्कस्थं ब्रह्म अभिप्रस्थितस्य तत्र कश्चन विशेषश्रुतः कौशीतक्याम् उपनिषदि। अयम् उपासकः मरणानन्तरं देवयानेन पथा, देवयानपन्थाः इति वर्तते खलु, छान्दोग्ये वर्तते। देवयानेन पथा पर्यङ्कस्थं ब्रह्म अभिप्रस्थितस्य, पर्यङ्कस्थं ब्रह्म प्राप्नोति सः, तदपि वर्तते अत्र। अयम् उपासकः पर्यङ्कस्थत्वेन रूपेण ब्रह्मणः प्राप्तिं लभते ब्रह्मलोके इति अस्ति। तर्हि ब्रह्मलोकं गत्वा पर्यङ्कस्थं ब्रह्म प्राप्तुम् अयं गच्छति। तदानीं व्यध्वनि इत्युक्ते मार्गमध्ये सुकृतदुष्कृतयोर्वियोगं कौशीतकिनः पर्यङ्कविद्यायाम् आमनन्ति। पर्यङ्कविद्याख्य उपासनस्य प्रकरणे वदन्ति, एवं लिखन्ति, एवं पठन्ति। स एतं देवयानं पन्थानम् आसाद्य अग्निलोकम् आगच्छति इत्युपक्रम्य, नाम देवयानं पन्थानम् उपक्रम्य स आगच्छति विरजां नदीं, विजरां नदीम् इति च पाठः अस्ति। विजराम् इति वा विरजाम् इति वा नदीं तां मनसैव आप्येति, तत् सुकृतदुष्कृते विधूनुते इति। विरजानदीतरणम् इति किञ्चित् मध्ये उच्यते। विरजानदी इति एका नदी वर्ण्यते, तस्याः तरणं नाम मनसा तरणं, मनसैव अत्येति इत्यस्ति। तस्मिन् समये सुकृतदुष्कृते विधूनुते इति च वर्तते। तत् किं यथा श्रुतं व्यध्वन्येव वियोगवचनं प्रतिपत्तव्यम् आहोस्वित आदावेव देहादपसर्पणे इति विचारणायाम्। अस्मिन् अधिकरणे विचारकः इत्युक्ते सुकृतदुष्कृतयोर्विधूननं कदा भवति इति एतावता निर्णयो न जातः खलु। पुण्यपापे विधूयात् इति अस्ति,
पुण्यपापयोस्त्यागस्तु कदा भवति इति तु नोक्तं, तर्हि तन्निर्णेतव्यं। तदानीम् एका श्रुतिः उपलभ्यते, कौशीतकीवाक्यं। तत्र उच्यते विरजानदीतरणानन्तरं सुकृतदुष्कृतयोर्हानम् इति ज्ञायते। तर्हि तद् यथाश्रुतमेव प्रतिपत्तव्यं न वा इति विचारः कर्तव्यः। यथाश्रुतं तथैव प्रतिपत्तव्यं, तथैव खलु उक्तम्। एकत्र श्रुतौ नास्ति चेत् श्रुत्यन्तरात् सङ्गृह्य अस्माभिः निर्णयः कर्तव्यः इत्येव। वयं न जानीमः सुकृतदुष्कृतयोस्त्यागः कदा भवति, नाशः कदा भवति इति। तर्हि विरजानदीतरणानन्तरम् इति ज्ञायते एकत्र, तथैव स्वीकर्तव्यम् इत्येवं प्राप्ते। श्रुतिप्रामाण्यात् यथाश्रुतिप्रतिपत्तिप्रसक्तौ पठति तथा न इति। साम्पराये तर्तव्याभावा तथा ह्यन्ये। साम्पराये इति साम्पराये गमने एव देहादपसर्पणे इदं विद्यासामर्थ्यात् सुकृतदुष्कृतहानं भवति इति प्रतिजानीते इति। यदा इदं शरीरं परित्यज्य गच्छति उपासकः, तदानीमेव तस्य सुकृतदुष्कृतयोर्हानं भवति। सुकृतदुष्कृतयोर्हानम् इति इयम् उपासनात्मकसगुणविद्या इति कृत्वा मया पूर्वोक्तरीत्या ज्ञातव्यं। सर्वांशेन हानमिति न, नाशः इति न, लोकान्तरप्रापकस्य नाशः तावदेव। नाम ब्रह्मलोकप्रापकपुण्यव्यतिरिक्तस्य पुण्यस्य पापसामान्यस्य च त्यागः अत्र उच्यते विद्यासामर्थ्यात्। विद्याविरोधित्वात् इत्यर्थः। विद्यायाः एव माहात्म्यं तत्, विद्यया विरुद्धं यत् तत्सर्वं नाशयति इत्यस्य अर्थः कः? विद्यायाः फलेन सह विरुद्धं। विद्या तु इयं विद्या ब्रह्मविद्या, नाम सगुणब्रह्मविद्या, ब्रह्मलोकप्रापिका। तस्मात् ब्रह्मलोकप्राप्तिरूपं यत् फलं, तेन फलेन विरुद्धं सर्वं नाशयति इत्यर्थः। ब्रह्मलोकप्राप्तिमतः इतः परं क्रममुक्तिर्वक्तव्या इति कृत्वा लोकान्तरप्राप्तिर्वा पुनर्जन्म वा न सम्भवति इहलोके। तस्मात् पुनर्जन्मप्रापकस्य सर्वस्यापि विद्याविरोधित्वं वर्तते इति कृत्वा तत्सर्वं नाशयति इति वक्तव्यम्। अयं च नाशः कदा? शरीरात् निष्क्रमणकाले एव, साम्पराये गमने एव, देहात् अपसर्पणे इदं विद्यासामर्थ्यात् सुकृतदुष्कृतहानं भवति इति प्रतिजानीते। हेतुं व्याचष्टे तर्तव्याभावादिति। न हि विदुषः सम्परेतस्य विद्यया ब्रह्म सम्प्रेप्सतः अन्तराळे सुकृतदुष्कृताभ्यां किञ्चित् प्राप्तव्यमस्ति। मध्ये सुकृतदुष्कृताभ्याम् इत्युक्ते त्यक्तव्याभ्यां सुकृतदुष्कृताभ्यां किमपि प्राप्तव्यमस्ति वा? नास्ति। यदर्थं कतिचित् क्षणान् अक्षीणे ते कल्प्ये याताम् इति। किञ्चित् क्षणपर्यन्तं नाम विरजानद्याः मनसा तरणम् इति यद् उक्तं खलु, तत्पर्यन्तं। वस्तुगत्या विरजानद्याः मनसा तरणम् इत्येतत् सर्वम् अनुष्ठेयं न। मनसा तरणमिति श्रुत्वा किं प्रतीयते? तत्र विरजानदी नाम काचन नदी वर्तते, तस्याः सङ्कल्पेन तरणं कर्तव्यं। सङ्कल्पं कर्तुम् अस्य मनः कार्यकरमेव नास्ति। इदानीं यदा मार्गमध्ये सः अस्ति, लोकान्तरं न प्राप्तवान्, शरीरान्तरं न परिगृहीतवान्, तस्यां दशायां मार्गमध्ये तस्य प्रज्ञा एव नास्ति। तर्हि कथं मनःपूर्वकसङ्कल्पादिकं तेन कर्तुं नैव शक्यते। तस्मात् मनसा सङ्कल्प्य इत्येतत् सर्वं चिन्तनार्थम् उच्यते, उपासनायां चिन्तनार्थम् उच्यते, न तु वस्तुगति इति ज्ञातव्यं। तस्मात् तदादाय वस्तुगतिः निर्णेतुं न शक्यते इत्याशयः। एवञ्च विरजानदीतरणम् इति मनसा तरणम् इत्येतत् एकम् अनुष्ठेयं नास्ति। यदि किञ्चित् अनुष्ठेयं स्यात् तर्हि तदानीं तदनुसारेण निर्णयः कर्तुं शक्यते स्म। पुण्यपापयोः नाशः तदा एव भवति, मार्गमध्ये भवति, न तु शरीरान् निष्क्रमणकाले इति वक्तुं शक्येत। परन्तु तथा नास्ति इति कृत्वा
शरीरनिष्क्रमणकाले एव सुकृतदुष्कृतयोः नाशः वक्तव्यः। कुतः? इतः परं तस्य उपयोगाभावात्। ब्रह्मलोकप्राप्त्यनन्तरमपि उपयोगो नास्ति, मार्गे अपि उपयोगो नास्ति इति स्थिते तत् अनेन सह किञ्चित् दूरं गच्छति इति वक्तव्यं नास्ति। विद्याविरुद्धफलत्वात् तु विद्यासामर्थ्येन तयोः क्षयः। विद्यासामर्थ्येन खलु तयोः क्षयो वक्तव्यः, विद्याविरुद्धफलत्वात् इति। विद्यासामर्थ्यम् इत्यस्य अर्थः वर्णितः मया पूर्वमेव उक्तं। स च यदैव विद्या फलाभिमुखी तदैव भवितुमर्हति इति। विद्यायाः यत् विद्याविरुद्धस्य विद्याफलेन विरुद्धस्य नाशः, विद्याफलेन यद्विरुद्धं तस्य नाशः कदा वक्तव्यः इत्युक्ते विद्या यदा फलोन्मुखी भवति तदा एव वक्तव्यः। विद्यायाः फलाभिमुख्यं कदा भवति? शरीरान् निष्क्रमणकाले एव। यतः शरीरस्थितिरेव तत्र प्रतिबन्धिका आसीत्। विद्यायाः फलोत्पत्तौ किं प्रतिबन्धकम् इत्युक्ते शरीरे प्रारब्धवशात् स्थितिः सा एव प्रतिबन्धिका। निर्गुणविद्या वा भवतु सगुणविद्या वा भवतु, उभयत्रापि प्रारब्धमेव प्रतिबन्धकं। प्रतिबन्धनाशे सति विद्या फलोन्मुखी जाता, इतः परं किमपि तत्र सङ्ग्राह्यं नास्ति। तस्मात् प्रागेव सन् अयं सुकृतदुष्कृतक्षयः पश्चात् पठ्यते इति। प्रागेव सन् अयं, प्रागेव जायमानः अयं, प्रागेव इत्युक्ते शरीरान् निष्क्रमणकाले एव जायमानः अयं सुकृतदुष्कृतक्षयः पश्चात् पठ्यते। केवलं पाठस्तु पश्चात् जातः तावदेव, पाठक्रमस्तु परिवर्तनीयः अर्थक्रमानुसारेण इत्येव। विरजानदीतरणानन्तरं भवति इति उक्तं। वस्तुगत्या विरजानदीतरणानन्तरम् इत्यपि नोक्तं। आगच्छति विरजां नदीं तां मनसा अप्येति तत् सुकृतदुष्कृते विधूनुते इत्युक्तम्। अथ इति शब्दो नास्ति, कृत्वा इत्यपि नास्ति, तीर्त्वा इत्यपि नास्ति, केवलं पाठमात्रं। विरजां नदीम् आगच्छति सुकृतदुष्कृतयोः नाशो भवति इत्युक्तं। त्वाप्रत्ययो नास्ति, एवञ्च आनन्तर्यवाचकः शब्दोऽपि नास्ति इत्यस्यां दशायां तदत्र सङ्ग्रहीतुं न शक्यते। पाठक्रममात्रेण आनन्तर्यं प्रतीयमानम् अत्र उपेक्ष्यते इति। तस्मात् प्रागेव सन् अयं सुकृतदुष्कृतक्षयः पश्चात् पठ्यते। पाठमात्रं पश्चात् कृतं तावदेव। तथा ह्यन्येऽपि शाखिनः ताण्डिनः शाट्यायनिनश्च प्रागवस्थायामेव सुकृतदुष्कृतहानम् आमनन्ति। अश्वैव रोमाणि विधूय पापम् इति। पश्यन्तु, प्रागेव आमनन्ति च केचिदन्ये। अश्वैव रोमाणि विधूय पापम् इति। तस्य पुत्रादायमुपयन्ति सुहृदः साधुकृत्यां दुषन्तः पापकृत्याम् इति उक्तं। तर्हि शाट्यायिनां वाक्ये कथमस्ति? शरीरात् निष्क्रमणात् प्रागेव सुकृतदुष्कृतयोस्त्यागः इति भवति। अपि च विद्यासामर्थ्यात् इत्युक्तं खलु, तस्य अयमपि अर्थः। विद्यासामर्थ्यं विद्यायाः फलं कदा जनयति इत्युक्ते विद्या यस्मिन् शरीरे उत्पन्ना तत्रैव अन्तिमक्षणे यदा कालो जायते तदा एव। पश्चात् तु विद्यायाः सामर्थ्यं कार्यं न करोति। विद्या यदा उत्पन्ना तदा एव तत् फलं जनयित्वा नश्यति। तर्हि शरीरनाशे एव तत् सम्भाव्यते। फलं तु उत्पन्नं, पश्चात् तस्य तत्र तदर्थं नाम लोकान्तरगतिरपि तद् फलान्तर्गता एव इति। फलाभिमुख्यम् एतत् शरीरे स्थितिकाले एव जायते, तदा एव तद्विपरीतस्य नाशोऽपि जायते इति वक्तव्यम् इति। अयं च विषयस्तु निर्गुणविद्यायाः अपि तुल्यः। किञ्चित् कालान्तरे इति तु नास्ति एव, परन्तु निर्गुणविद्याविषये शङ्का न भवति। तत्र मध्ये गमनं, तत्र विरजानदीतरणम् इत्यादिकं किमपि नास्ति किल, अतः तत्सर्वम् अत्र नास्ति इति कृत्वा सगुणविद्यायामेव इयं शङ्का जायते। निर्गुणविद्यायां तु शङ्का एव न जायते। विद्यामाहात्म्यात् तदानीमेव पुण्यपापयोः क्षयो भवति वा पश्चात् भवति वा इति शङ्कायाः एव अवकाशो नास्ति। छन्दतः उभयाविरोधात् इति। यदि च देहाद् अपसृप्तस्य देवयानेन पथा प्रस्थितस्य अर्धपथे सुकृतदुष्कृतयोः सुकृतदुष्कृतक्षयः अभ्युपगम्येत, ततः पतिते देहे यमनियम विद्याभ्यासात्मकस्य
सुकृतदुष्कृतक्षयहेतोः पुरुषप्रयत्नस्य इच्छातः अनुष्ठानानुपपत्तेः अनुपपत्तिरेव तद्धेतुकस्य सुकृतदुष्कृतक्षयस्य स्यात् इति। पश्यन्तु, वस्तुस्थितिमादाय भवता कल्प्यते चेत् अयं प्रयत्नपूर्वकं सामर्थ्यं पूर्वमेव यमनियमादिसामर्थ्यं प्राप्य तत् प्राप्तस्य सामर्थ्यस्य उपयोगं कृत्वा प्रयत्नपूर्वकम् इच्छातः प्रयत्नपूर्वकं सुकृतदुष्कृतयोस्त्यागं करोति इति वक्तव्यम्। एतत् सम्भवति वा? नैव सम्भवति। तर्हि सुकृतदुष्कृतयोस्त्याग एव न स्यादित्येव स्यात्। यतः मध्ये अस्य सामर्थ्यं नास्ति प्रज्ञाभावात् इति। तस्मात् पूर्वमेव साधकावस्थायां छन्दतः अनुष्ठानं तस्य स्यात्। तत्पूर्वकञ्च सुकृतदुष्कृतहानम् इति द्रष्टव्यं। यदि बुद्धिपूर्वकम् अयं त्यजति इति कल्प्यते तर्हि बुद्धिपूर्वकं त्यागोऽपि कदा वक्तव्यः? देहस्थितिकाले एव वक्तव्यः इति। इदं तु वाच्यार्थमादाय उक्तं। वस्तुगत्या बुद्धिपूर्वकं त्यागः इति तु नास्ति। विद्यासामर्थ्यात् नाशो जायते तावदेव। एवं निमित्तनैमित्तिकयोरुपपत्तिः ताण्डि शाट्यायिनि श्रुत्योश्च सङ्गतिः इति। गतेरर्थवत्वम् उभयथा अन्यथा हि विरोधः इति एकं लघु अधिकरणम् इदमपि समापयामि। गतेरर्थवत्वम् उभयथा अन्यथा हि विरोधः इति। अत्र किं चिन्त्यते? उपसंहारविचारे एव। क्वचित् पुण्यपापहानसन्निधौ देवयानः पन्थाः श्रूयते क्वचिन्न। तत्र संशयः। तत्र देवयानपन्था इति वर्तते। देवयानं पन्थानम् आरुह्य अयं ब्रह्मलोकं गच्छति इति वक्तव्यं। कुत्रचित् किं भवति? अयं देवयानः पन्थाः कस्यचित् उपासनस्य सन्निधौ नैव पठितः। तर्हि किं कर्तव्यम् इत्युक्ते अन्यत्र श्रुतम् उपसंहर्तव्यम् इति निर्णयः क्रियते। तदर्थम् इदमधिकरणं। क्वचित् पुण्यपापसन्निधौ पुण्यपापहानसन्निधौ इत्युक्ते पुण्यपापे विधूय ब्रह्मलोकं गच्छति इति वर्तते। कथं गच्छति इति वक्तव्यं खलु? केन पथा गच्छति इति वक्तव्यं। सः पन्थाः न श्रूयते कस्याञ्चित् शाखायां। तर्हि तदुपसंहर्तव्यम् इति निर्णयः क्रियते। देवयानः पन्थाः श्रूयते क्वचिन्न। तत्र संशयः। किं हानौ अविशेषेणैव देवयानः पन्थाः सन्निपतेत् उत विभागेन? विभागेन इत्युक्ते क्वचित् सन्निपतेत् क्वचिन्न इति। यत्र श्रुतं तत्र देवयानः पन्थाः वर्तते, यत्र न श्रुतं तत्र नास्ति इति वक्तव्यं वा इति शङ्का। यथा तावत् हानौ अविशेषेण उपायन अनुवृत्तिरुक्ता, एवं देवयानानुवृत्तिरपि भवितुमर्हति इत्यस्यां प्राप्तौ आचक्ष्महे गतेः देवयानस्य पथः अर्थवत्वम् उभयथा विभागेन भवितुमर्हति। अत्र किञ्चित् ज्ञातव्यमस्ति। अस्मिन् इदम् अधिकरणं साक्षात् किमर्थम् आगतम् इत्युक्ते क्वचित् देवयानः पन्थाः न उपसंहर्तव्यः इति वक्तुमेव। यतः यत्र देवयानः पन्थाः न श्रुतः सगुणविद्यायां तत्र तस्य उपसंहारो भवति इति विशिष्य वक्तव्यं नास्ति। परन्तु वक्तव्यं कुत्र इत्युक्ते यत्र तु निर्गुणविद्या वर्तते तत्रापि पुण्यपापयोर्हानं श्रुतं, तत्रापि देवयानपन्थाः उपसंहर्तव्यो न वा इत्येव विचारः कर्तव्यः। सगुणविद्यायां तु उपसंहारः अपेक्षते एव। निर्गुणविद्यायां किं भवति? निर्गुणविद्या इत्युक्ते आथर्वणिकानां वाक्यं, मुण्डकोपनिषद्वाक्यम् उदाहृतं। तदा विद्वान् पुण्यपापे विधूय निरञ्जनः परमं साम्यमुपैति इति उक्तम्। इयं च निर्गुणविद्या। निर्गुणसाक्षात्कारानन्तरं तत्रापि पुण्यपापयोर्विधूननं श्रुतं। तर्हि पुण्यपापयोर्विधूननं श्रुतम् इत्येतावन्मात्रेण देवयानः पन्थाः तत्र उपसंहर्तव्यो न वा इति शङ्कायां न उपसंहर्तव्यः। एवमेवं हान्यधिकरणोक्तन्यायानुसारम् उपसंहारः कर्तव्यः इति प्राप्तम्। सुकृतदुष्कृतहानशेषत्वात् इति। एवं देवयानः पन्थाः। एवञ्च एकस्यां शाखायां सुकृतदुष्कृतयोर्हानञ्च श्रुतं, देवयानपन्थाश्च श्रुतः।
तर्हि अन्यत्रापि सुकृतदुष्कृतयोः हानं श्रुतं कुत्र निर्गुणविद्यायां तत्रापि अयं पन्थाः उपसंहर्तव्यो न वा इत्युक्ते न उपसंहर्तव्यः इति निर्णयः क्रियते। कुतः? गतेरर्थवत्वात् गतेः देवयानस्य पथः गतिशब्दस्य अत्र पथः इत्यर्थः मार्गः पन्थाः इत्यर्थः गतेः पथः अर्थवत्वम् उभयथा विभागेन भवितुमर्हति। नाम विभागेनैव भवति उभयथा एव भवति विभागं कृत्वा एव ज्ञातव्यं न तु अविशेषेण सर्वत्र एकरूपेण इति तत्र कश्चन विभागः अपेक्षते। कुतः? क्वचित् अर्थवती गतिः क्वचित् न इति न अविशेषेण विभागेनैव ज्ञातव्यं न तु अविभागेन अविशेषेण इत्यर्थः अविशेषेण न ज्ञातव्यं। यत्र प्रयोजनमस्ति तत्र उपसंहर्तव्यं यत्र प्रयोजनं नास्ति तत्र न उपसंहर्तव्यं। तर्हि सगुणविद्यायां प्रयोजनमस्ति गतेः मार्गस्य उपयोगः वर्तते। कुतः? तत्र गतिरस्ति अतः मार्गस्य अपेक्षा वर्तते तस्मात् तत्र उपसंहर्तव्यं। निर्गुणविद्यायां तु गमनं नास्ति तस्मात् मार्गस्य उपयोगो नास्ति तस्मात् मार्गवाक्यानि न उपसंहर्तव्यानि। अन्यथा हि अविशेषेणैव एतस्यां गतौ अङ्गीक्रियमाणायां विरोधः स्यात्। पुण्यपापे विधूय निरञ्जनः परमं साम्यमुपैति इत्यस्यां श्रुतौ देशान्तरप्रापणी गतिः विरुध्येत। देशान्तरं प्राप्तव्यमित्युक्ते अत्र विरोधः स्यात्। कथं विरोधः इत्युक्ते कथं हि निरञ्जनः अगन्ता देशान्तरं गच्छेत्। अयं निरञ्जनः सर्वथा पुण्यपापरहितः अयं कथं देशान्तरं गच्छेत्? गन्तव्यं च परमं साम्यं न देशान्तरप्राप्त्या यत्तम् इति तत्र परमं साम्यम् उक्तं केवलं साम्यं न। सामान्यतः साम्यं चेत् तत्र अन्यत्र प्राप्तुं शक्यते। इदं तु परमं साम्यम् इति परमम् इति विशेषणं किमर्थम् इत्युक्ते इदम् ऐक्यमेव इति परमं साम्यम् इत्यनेन ऐक्यम् उच्यते। इदं साम्यमेव न एकत्वं। यतः साम्यम् इति पदम् अर्थद्वये प्रयुज्यते। सादृश्यम् इत्यर्थेपि साम्यशब्दः अस्ति ऐक्यम् इत्यर्थेपि साम्यशब्दः अस्ति। सामानाधिकरण्यम् इत्यत्र एकाधिकरण्यम् इत्यर्थः ऐकाधिकरण्यम् इत्यर्थः। अतः समशब्दः तत्र ऐक्यपरः एकत्वपरः इति कृत्वा समशब्दस्य उभयत्र श्रवणात् साम्यम् इति शब्दः कस्मिन् अर्थे प्रकृते प्रयुक्तः इति शङ्का माभूत् इति कृत्वा श्रुतिरेव विशेषणं प्रक्षिपति परमं साम्यमिति। तस्मात् एकत्वम् इत्यर्थः विवक्षितः। एकत्वं प्राप्तस्य पुनः किमर्थं देशान्तरगमनम् इति गन्तव्यं च परमं साम्यं न देशान्तरप्राप्त्यायत्तमिति आनर्थक्यमेवात्र गतेः मन्यामहे। गतेः मार्गस्य आनर्थक्यमेव वैयर्थ्यमेव मन्यामहे इति। अन्यथा विरोधो भवति। सूत्रार्थः योजितः उपपन्नस्तल्लक्षणार्थोपलब्धेर्लोकवत् इति। उपपन्नश्चायम् उभयथा भावः क्वचित् अर्थवती गतिः क्वचित् न इति। तल्लक्षणार्थोपलब्धे कोऽर्थः? गतिकारणीभूतो ह्यर्थः पर्यङ्कविद्यादिषु सगुणेषु उपासनेषु उपलभ्यते। तत्र इत्युक्ते गतेः प्रयोजनमस्ति तत्र प्रयोजनं च वर्ण्यते तत्रैव। तत्र हि पर्यङ्कारोहणं पर्यङ्कस्थेन ब्रह्मणा संवदनं विशिष्टगन्धादिप्राप्तिश्च तत्र लोकान्तर लभ्याः विभूतयः वर्ण्यन्ते। तच्च लोकान्तरम् अन्यत्र इति कृत्वा तत्र प्राप्त्यर्थं गतिः अपेक्षते मार्गः अपेक्षते। तत्र पर्यङ्कस्थेन ब्रह्मणा सह संवदनं पर्यङ्कस्थः हिरण्यगर्भः सः तत्र एतम् उपासकं पर्यङ्के उपावेश्य स्वेन सह उपावेश्य संवादादिकं शास्त्रार्थसंवादो भवति इत्यपि वर्ण्यते। तत्र सर्वं तत्र उपनिषदि वर्णितमस्ति। एतत् सर्वं विशिष्टं फलं तत् प्राप्तुं लोकान्तरं गन्तव्यं वर्तते। तत्र अर्थवती गतिः न तु सम्यक् दर्शने तल्लक्षणार्थोपलब्धिरस्ति। सम्यक् दर्शनं नाम तत्त्वज्ञाने सति तत्र एतादृशं किमपि विभूतिविशेषः इतः परं प्राप्तव्यः नास्ति। न हि आत्मैकत्वदर्शिनाम् आप्तकामानां इहैव दग्धाशेषक्लेशबीजानाम् आरब्धभोगकर्माशय
क्षपणव्यतिरेकेण अपेक्षितव्यं किञ्चिदस्ति तत्र अनर्थिका गतिः इति। प्रारब्धभोगकर्मक्षयमात्रम् अनेन अपेक्षणीयमस्ति, अन्यत् किमपि अनेन नापेक्षते इति। लोकवच्चैष विभागो द्रष्टव्यः। यथा लोके ग्रामप्राप्तौ देशान्तरप्रापणः पन्थाः अपेक्षते। अत्र लौकिकं दृष्टान्तं ददाति। अत्र सूत्रं पश्यन्तु। उपपन्नस्तल्लक्षणार्थोपलब्धिर्लोकवत् इत्युक्तं। लोकवत् इति दृष्टान्तः दीयते। तत्र प्राप्तिः इति शब्दमात्रेण न भ्रमितव्यम् अस्माभिः इति। अत्र तु ब्रह्मवेद ब्रह्मैव भवति इति ब्रह्मभाव एव प्राप्तिः उक्ता इति कृत्वा प्राप्तिशब्दमात्रं श्रुत्वा न भ्रमितव्यम् इत्येतर्थं लौकिकं दृष्टान्तं ददाति। लोकवच्चैष विभागो द्रष्टव्यः। यथा लोके ग्रामप्राप्तौ देशान्तरप्रापणः पन्थाः अपेक्षते, न आरोग्यप्राप्तौ। आरोग्यप्राप्त्यर्थम् एतद् भुक्त्वा एतेन औषधेन तव आरोग्यं भविष्यति इत्युक्ते आरोग्यं प्राप्नोषि त्वम् इत्युक्ते कुत्र गत्वा प्राप्नोमि इति प्रश्नो भवति वा? न भवति। अत्रैव इति तद्वत् जातमिदम्। अतः प्राप्तिशब्दं श्रुत्वा न भ्रमितव्यम् इति। भूयश्चैनं विभागं चतुर्थाध्याये निपुणतरम् उपपादयिष्यामः। अयं विभागः सम्यक् वर्तते इति तु चतुर्थाध्याये मार्गवर्णनादिकं क्रियते। देवयानः पन्थाः कीदृशः, तत् कस्य अपेक्षते कस्य नापेक्षते इति तु फलाध्याये निर्गुणब्रह्मज्ञानस्य किं फलं सगुणज्ञानस्य च किं फलमिति विशेषेण तत्र निरूप्यते। तत्र स्पष्टम् उपपादयिष्यामः। ओम शन्नो मित्रशम्मरणः शन्नो भवत्प्रतिमा शन्नो इन्द्रो बृहस्पतिः शन्नो विष्णुरुद्रः नमो ब्रह्मणे नमस्ते वायो तुमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं तमोवादिशं सत्यमवादिशं तन्मामावीतद्वक्तारमावीराविन्नाम् आवीतद्वक्तारम्। ओम शान्ति शान्ति शान्तिः। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्ति शान्ति शान्तिः। ओम निश्चिन्तसामृषभो विश्वरूपः छन्दोभ्यो